श्रीगुरुभ्यो नमः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। यत्पादाम्बुजचिन्तनं तनुमतां सन्तानशाखायते भाष्यं यद्बणितं चिरन्तनगवी हैयङ्गवीनायते। यस्याज्ञाखिललोकमौलिवलभिमालासु मालायते तस्मै शङ्करदेशिकाय नमसां साहस्रमाशास्महे। येने ऋताः प्रवर्तन्ते प्राणिनः स्वेषु कर्मसु तं वन्दे परमात्मानं स्वात्मानं सर्वदेहिनां। यस्य पादांशु सम्भूतं विश्वं भाति चराचरं पूर्णानन्दं गुरुं वन्दे तं पूर्णानन्दविग्रहम्। ॐ आप्यायन्तु ममाङ्गानि वाक्प्राणचक्षुश्रोत्रमथो बलमिन्द्रियाणि च सर्वाणि। सर्वं ब्रह्मोपनिषदं माहां ब्रह्म निराकुर्यां मा ब्रह्म निराकरोत्। अनिराकरणं मे अस्त्वनिराकरणं मे अस्तु। तदात्मानि निरतेय उपनिषत्सु धर्मास्ते मयि सन्तु ते मयि सन्तु। ओम शान्तिः शान्तिः शान्तिः। केनेशितम् इत्याद्योपनिषत् परब्रह्मविषया वक्तव्या इति नवमस्य अध्यायस्य आरम्भः। प्रागेतस्मात् कर्माणि अशेषतः परिसमापितानि। समस्तकर्माश्रयभूतस्य च प्राणस्य उपासनान्युक्तानि कर्माङ्गसामविषयानि च। अनन्तरञ्च गायत्रसामविषयं दर्शनं वंशान्तमुक्तं कार्यम्। सर्वमेतद् यथोक्तं कर्म च ज्ञानं च सम्यग् अनुष्ठितं निष्कामस्य मुमुक्षोः सत्त्वशुद्ध्यर्थं भवति। सकामस्य तु ज्ञानरहितस्य केवलानि श्रौतानि स्मार्तानि च कर्माणि दक्षिणमार्गप्रतिपत्तये पुनरावृत्तये च भवति। स्वाभाविक्या तु अशास्त्रीयया प्रवृत्तया पश्वाधिस्थावरान्त अधोगतिः स्यात्। अथैतयोः पतोर्न कतरेण च तानिमानि क्षुद्राण्यसकृदावर्तीनि भूतानि भवन्ति जायस्व म्रियस्वमेत्येतत् तृतीयं स्थानम् इति श्रुतेः। प्रजाः तिस्रो अत्यायमीयुः इति च मन्त्रवर्णात्। विशुद्धसत्त्वस्य तु निष्कामस्य एव बाह्यात् अनित्यात् साध्यसाधनसम्बन्धात् इह कृतात् पूर्वकृताद्वा संस्कारविशेषोद्भावविरक्तस्य प्रत्यगात्मविषया जिज्ञासा प्रवर्तते। तदेतद्वस्तु प्रश्नप्रतिवचनलक्षणया श्रुत्या प्रदर्श्यते केनेशितम् इत्याद्या। काठके च उक्तं पराञ्चिखानि व्यतृणत् स्वयंभूः तस्मात् परां पश्यति नान्तरात्मन् कश्चिद्धीरा प्रत्यगात्ममैक्षत्। आवृत्तचक्षुः अमृतत्वमिच्छन् इत्यादि। परीक्ष्य लोकान् कर्मचितान् ब्राह्मणो निर्वेदमाया नास्त्यकृतः कृतेन। तद्विज्ञानार्थं स गुरुमेवाभिगच्छेत् समित्पाणिश्रोत्रियं ब्रह्मनिष्ठम् इत्याद्या अथर्वणे च। एवं हि विरक्तस्य प्रत्यगात्मविषयं विज्ञानं श्रोतुं मन्तुं विज्ञातुं च सामर्थ्यम् उपपद्यते नान्यथा। एतस्माच्च प्रत्यगात्मब्रह्मविज्ञानसंसारबीजम् अज्ञानं कामकर्मप्रवृत्तिकारणम् अशेषतः निवर्तते। तत्र को मोहः कः शोकः एकत्वमनुपश्यतः इति मन्त्रवर्णात्। तरति शोकमात्मवित् इति। भिद्यते हृदयग्रन्थिश्छिद्यन्ते सर्वसंशयाः
क्षीयन्ते चास्य कर्माणि तस्मिन् दृष्टे परावरे इत्यादि श्रुतिभ्यश्च। कर्मसहितादपि ज्ञानात् एतत् सिद्ध्यतीति चेत् न वाजसेनयके तस्य अन्यकारणत्ववचनात्। जायामे स्यात् इति प्रस्तुत्य पुत्रेण अयं लोको जय्यो नान्येन कर्मणा पितृलोको विद्यया देवलोकः इति आत्मना अन्यस्य लोकत्रयस्य कारणत्वं मुक्तं वाजसेनयके। तत्रैव च पारिव्राज्यविधाने हेतुरुक्तः। किं प्रजया करिष्यामो येषां नोऽयमात्मायन् लोकः इति। तत्रायं हेत्वर्थः प्रजाकर्म तत् संयुक्तविद्याभिः मनुष्यपितृदेवलोकत्रयसाधनैः अनात्मलोकप्रतिपत्तिकारणैः किं करिष्यामः। न च अस्माकं लोकत्रयम् अनित्यं साध्यसाधनम् इष्टम्। येषाम् अस्माकं स्वाभाविकः अजः अजरः अमृतः अभयः न वर्धते कर्मणा नो कनीयान् निश्चित्य लोक इष्टः। स च नित्यत्वात् अविद्यानिवृत्तिव्यतिरेकेण अन्यसाधननिष्पाद्यः। तस्मात् प्रत्यगात्मब्रह्मविज्ञानपूर्वकः सर्व एषणासन्न्यास एव कर्तव्य इति। कर्मसहभावित्वाविरोधात् च प्रत्यगात्मब्रह्मविज्ञानस्य न हि उपात्तकारकफलभेदविज्ञानेन कर्मणा प्रत्यस्तम् इतः सर्वभेददर्शनस्य प्रत्यगात्मब्रह्मविषयस्य सहभावित्वम् उपपद्यते। वस्तुप्राधान्ये सति अपुरुषतन्त्रत्वात् ब्रह्मविज्ञानस्य। तस्मात् दृष्ट अदृष्टेभ्यो बाह्यसाधनसाध्येभ्यो विरक्तस्य प्रत्यगात्मविषया ब्रह्मजिज्ञासेयं केनेशितम् इत्यादिश्रुत्या प्रदर्श्यते। शिष्याचार्यप्रश्नप्रतिवचनरूपेण कथं तु सूक्ष्मवस्तुविषयत्वात् सुखप्रतिपत्तिकारणं भवति, केवलतर्कागम्यत्वं च दर्शितं भवति। नैष तर्केण मतिरापनेया इति श्रुतिश्च। आचार्यवान् पुरुषो वेद आचार्याद्दैव विद्या विदिता साधिष्टं प्रापदिति तद्विद्धिः प्रणिपातेन इत्यादि श्रुतिस्मृतिनियमाच्च कश्चित् गुरुं ब्रह्मनिष्ठं विधिवत् उपेत्य प्रत्यगात्मविषयाद् अन्यत्र शरणम् अपश्यन् अभयं नित्यं शिवम् अचलम् इच्छन् प्रच्छेति कल्प्यते। ॐ केनेषितं पतति प्रेषितं मनः केन प्राणप्रथमः प्रैतियुक्तः केनेषितां वचामिमां वदन्ति चक्षुश्रोत्रं क ऊदेवो युनक्ति। केन ईशितं केन कर्ता ईशितम् इष्टम् अभिप्रेतं सद्मनः पतति गच्छति स्वविषयं प्रतीतीति संबध्यते। ईशेः अभीक्ष्णया अर्थस्य गत्यर्थस्य च इह असंभवात् इच्छार्थस्यैव एतद्रूपमिति गम्यते। ईशितम् इति इट् प्रयोगस्तु छान्दसः। तस्यैव प्रपूर्वस्य नियोगार्थे प्रेषितम् इत्येतत्। तत्र प्रेषितम् इति एव उक्ते प्रेषयितृ प्रेषणविशेषविषय आकाङ्क्षा स्यात्। केन प्रेषयितृ विशेषेण कीदृशं वा प्रेषणम् इति। ईशितम् इति तु विशेषेण सति तदुभयं निवर्तते। कस्य इच्छामात्रेण प्रेषितम् इत्यर्थविशेषनिर्धरणात्। यदि एषः अर्थः अभिप्रेतः स्यात् केनेषितम् इत्येतावतैव सिद्धत्वात् प्रेषितम् इति न वक्तव्यम्। अपि च शब्दाधिक्याद् अर्थाधिक्यं
युक्तमिति इच्छया कर्मणा वाचा वा केन प्रेषितम् इत्यर्थविशेषः अवगन्तुं युक्तः। न प्रश्नसामर्थ्यात् देहादिसङ्गातात् अनित्यात् कर्मकार्याद् विरक्तः, अतः अन्यकूटस्थं नित्यं वस्तु बुभुत्समानः पृच्छतीति सामर्थ्यात् उपपद्यते। इतरथा इच्छा वाक् कर्मभिः देहादिसङ्घातस्य प्रेरयितृत्वं प्रसिद्धमिति प्रश्नः अनर्थकः एव स्यात्। एवमपि प्रेषितशब्दस्य अर्थः न प्रदर्शित एव। न संशयवतः अयं प्रश्न इति प्रेषितशब्दस्य अर्थविशेषे उपपद्यते। किं यथा प्रसिद्धमेव कार्यकरणसङ्घातस्य प्रेषयितृत्वं किं वा सङ्घातव्यतिरिक्तस्य स्वतन्त्रस्य इच्छामात्रेणैव मनादिप्रेषयितृत्वम् इत्यस्य अर्थस्य प्रदर्शनार्थं केनेषितं पतति प्रेषितं मन इति विशेषणाद्वयम् उपपद्यते। ननु स्वतन्त्रमनः स्वविषये स्वयं पतति इति प्रसिद्धं, तत्र कथं प्रश्न उपपद्यत इति उच्यते। यदि स्वतन्त्रं मनः प्रवृत्तिः निवृत्तिविषये स्यात् तर्हि सर्वस्य अनिष्टचिन्तनं न स्यात्, अनर्थं च जनान् संकल्पयति। अभ्यग्रदुःखे च कार्ये वार्यमाणम् अपि प्रवर्तत एव मनः, तस्मात् युक्त एव केनेषितम् इत्यादि प्रश्नः। केन प्राणः युक्तः नियुक्तः प्रेरयितः सन् प्रैति गच्छति स्वव्यापारं प्रेति प्रथम इति प्राणविशेषं स्यात्, तत्पूर्वकत्वात् सर्वेन्द्रियप्रवृत्तीनां। केन ईशितां वाचम् इमां शब्दलक्षणां वदन्ति लौकिकाः, तथा चक्षुः श्रोत्रं च स्वे स्वे विषये क उ देवः द्योतवान् युनक्ति निर्युङ्क्ते प्रेरयति। एवं पृष्टवते योग्यायाः गुरुः, शृणु यत् त्वं पृच्छसि मन आदि करणजातस्य को देवः, स्वविषयं प्रति प्रेरयिता कथं वा प्रेरयति इति। श्रोत्रियस्य श्रोत्रं मनसो मनो यद्वाचोह वाचं स उ प्राणस्य प्राणः चक्षुश्चक्षुः अतिमुच्य धीराः प्रत्येस्मान् लोकादमृता भवन्ति। श्रोत्रस्य श्रोत्रं शृणोति अनेनेति श्रोत्रं शब्दस्य श्रवणं प्रतिकरणं शब्दाभिव्यञ्जकं श्रोत्रम् इन्द्रियं। तस्य श्रोत्रं स यस्त्वया पृष्टः चक्षुश्रोत्रं कौ देवा युनक्ति इति। असौ अयं विशिष्टः श्रोत्रादीनि निर्युङ्क्त इति वक्तव्ये, ननु एतद् अनुरूपं प्रतिवचनं श्रोत्रस्य श्रोत्रमिति नैष दोषः, तस्य अन्यथा विशेषानवगमनात्। यदि हि श्रोत्रादिव्यापारव्यतिरिक्तेन स्वव्यापारेण विशिष्टः श्रोत्रादिनियुक्ता अवगम्यते दात्रादिप्रयोक्तृवत्, तदेदमननुरूपं प्रतिवचनं स्यात्। न त्वहि श्रोत्रादीनां प्रयुक्ता स्वव्यापारविशिष्टः लवित्रादिवत् अधिगम्यते। श्रोत्रादीनामेव तु संहतानां व्यापारेण लोचना संकल्पाद्यवसायलक्षणेन फल अवसानलिङ्गेन अवगम्यते। अस्ति हि श्रोत्रादिभिरसंहतः यत् प्रयोजनप्रयुक्तः श्रोत्रादिकलापः गृहादिवत् इति। संहतानां परार्थत्वात् अवगम्यते श्रोत्रादीनां प्रयुक्ता, तस्मात् अनुरूपमेवेदं प्रतिवचनं श्रोत्रस्य श्रोत्रमित्यादि। कः पुनरत्र पदार्थः श्रोत्रस्य श्रोत्रमित्यादेः? न ह्यत्र श्रोत्रस्य श्रोत्रान्तरेण अर्थः यथा प्रकाशस्य प्रकाशान्तरेण। नैष दोषः। अयम् अत्र पदार्थः
श्रोत्रं तावत् स्वविषयव्यञ्जनसामर्थ्यं दृष्टम्। तत्तु स्वविषयव्यञ्जनसामर्थ्यं श्रोत्रस्य चैतन्ये हि आत्मज्योतिषि नित्यसंहते सर्वान्तरे सति भवति, न असति इति। अतः श्रोत्रस्य श्रोत्रमित्याद्युपपद्यते। तथा च श्रुत्यन्तराणि आत्मनैवायं ज्योतिषास्ते तस्य भासा सर्वमिदं विभाति येन सूर्यस्तपति तेजसेद्धः इत्यादीनि। यदादित्यगतं तेजो जगद्भासतेऽखिलं क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत इति च गीतासु। काठके च नित्यो नित्यानां चेतनश्चेतनानाम् इति। श्रोत्राद्येव सर्वस्य आत्मभूतं चेतनम् इति प्रसिद्धम्। तदिह निवर्तयते अस्ति किमपि विद्वद्बुद्धिगम्यं सर्वान्तरतमं कूटस्थम् अजम् अजरम् अमृतम् अभयं श्रोत्रादेः अपि श्रोत्रादि तत्सामर्थ्यनिमित्तम् इति प्रतिवचनं शब्दार्थश्च उपपद्यत एव। तथा मनसः अन्तःकरणस्य मनः न ह्यन्तःकरणम् अन्तरेण चैतन्यज्योतिषो दीधितिं स्वविषयसङ्कल्पाद्यवसायादिसमर्थं स्यात्। तस्मात् मनसः अपि मन इति। इह बुद्धिमनसि एकीकृत्य निर्देशः मनस इति। यद्वाचोह वाचं यच्छब्दः यस्माद् अर्थे श्रोत्रादिभिः सर्वैः सम्बध्यते यस्मात् श्रोत्रस्य श्रोत्रं यस्मान् मनसो मन इत्येवं। वाचोह वाचमिति द्वितीया प्रथमात्वेन विपरिणम्यते प्राणस्य प्राण इति दर्शनात्। वाचोह वाचोमित्येतद् अनुरोधेन प्राणस्य प्राणमिति कस्माद्वितीयैव न क्रियते? न बहूनाम् अनुरोधस्य युक्तत्वात्। वाचम् इत्यस्य वागिति एतावद् वक्तव्यम्। स उ प्राणस्य प्राण इति शब्दद्वयानुरोधेन। एवं हि बहूनाम् अनुरोधो युक्तः कृतः स्यात्। पृष्टं च वस्तु प्रथमयैव निर्दिष्टुं युक्तम्। स यस्त्वया पृष्टः प्राणस्य प्राणाख्यावृत्तिविशेषस्य प्राणः तत्कृतं हि प्राणस्य प्राणान् असामर्थ्यं। न हि आत्मना अनधिष्ठितस्य प्राणान् उपपद्यते। को ह्येवान्यात्कप्राणाद्यदेश आकाश आनन्दो न स्यात्। ऊर्ध्वं प्राणमुन्नयनत्यपानं प्रत्यगस्यति इत्यादि श्रुतिभ्यः। इहापि च वक्ष्यते येन प्राणः प्रणीयते तदेव ब्रह्मत्वं विद्धि इति। श्रोत्रादि इन्द्रियप्रस्तावे घ्राणस्यैव ग्रहणं युक्तं न तु प्राणस्य। सत्यमेवं प्राणग्रहेणैव तु घ्राणस्य ग्रहणं कृतमेव मन्यते श्रुतिः। सर्वस्यैव करणकलापस्य यदर्थप्रयुक्ता प्रवृत्तिः तद्ब्रह्मेति प्रकरणार्थो विवक्षितः। तथा चक्षश्चक्षुरूपप्रकाशकस्य चक्षुषः यद्रूपग्रहणसामर्थ्यं तदात्मचैतन्य अधिष्ठितस्यैव। अतः चक्षश्चक्षुः। प्रष्टुः पृष्टस्य अर्थस्य ज्ञातुमिष्टत्वात् श्रोत्रादेः श्रोत्रादिलक्षणं यथा उक्तं ब्रह्म ज्ञात्वा इत्यादि ह्रियते अमृता भवन्ति इति। फलश्रुतेश्च ज्ञानाद्यमृतत्वं प्राप्यते ज्ञात्वा विमुच्यते इति सामर्थ्यात्। श्रोत्रादिकरणकलापमुज्झित्वा श्रोत्रादौ हि आत्मभावं कृत्वा तदुपाधिः सन् तदात्मना जायते म्रियते संसरति च। अतः श्रोत्रादेः श्रोत्रादिलक्षणं ब्रह्म आत्म इति विदित्वा अतिमुच्य श्रोत्रादि आत्मभावं परित्यज्य ये श्रोत्रादि आत्मभावं परित्यजन्ति ते धीराः धीमन्तः। न हि विशिष्टधीमत्वम् अन्तरेण श्रोत्राद्यात्मभावः शक्यः परित्यक्तुम्।
प्रेत्य व्यावृत्य अस्माद् लोकान् पुत्रमित्रकलत्रबन्धुषु ममाहं भावः संव्यवहारलक्षणात् त्यक्तसर्वैषणभूत्येव इत्यर्थः। अमृता अमरणधर्मणो भवन्ति न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः। पराञ्छिकानि व्यतृणत् स्वयंभू तस्मात् परां पश्यति नान्तरात्मन् कश्चिद्धीरा प्रत्यगात्ममैक्षत्। आवृत्तचक्षुः अमृतत्वमिच्छन् यदा सर्वे प्रमुच्यन्ते कामा येस्य हृदि श्रुताः अत्र ब्रह्म समश्नुते इत्यादि श्रुतिभ्यः। अथवा अतिमुच्यते अनेनैवेषणस्य त्यागस्य सिद्धत्वात् अस्मान् लोकात् प्रेत्य अस्मात् शरीरात् अपेत्य मृत्येत्यर्थः। यस्मात् श्रोत्रादेः अपि श्रोत्रादि आत्मभूतं ब्रह्म अतः। न तत्र चक्षुर्गच्छति न वाग्गच्छति नो मनो न विद्मो न विजानीमो यथैतद् अनुशिष्यादन्यदेव तद्विदिता तथो अविदितादधी इति शुश्रुमपूर्वेषां येनस्तद्व्याचचक्षिरे। न तत्र तस्मिन् ब्रह्मणि चक्षुः गच्छति स्वात्मनि गमन असम्भवात् तथा न वाग्गच्छति। वाचा हि शब्द उच्चार्यमाणः अभिधेयं प्रकाशयति यदा तदा अभिधेयं प्रतिवाग्गच्छति इत्युच्यते। तस्य च शब्दस्य तन्निवर्तकस्य च करणस्य आत्मा ब्रह्म अतः न वाग्गच्छति। यथा अग्निर्दाहकः प्रकाशश्चापि सन् न ह्यात्मानं प्रकाशयति दहति वा तद्वत्। नो मनः मनश्च अन्यस्य संकल्पयितृ अध्यावसायितृ च सद् न आत्मानं संकल्पयति अध्यावस्यति च तस्यापि ब्रह्मेति। इन्द्रियमनोभ्यां हि वस्तुनः विज्ञानं तद् अगोचरत्वं न विद्मः तद्ब्रह्म ईदृशम् इति। अतः न विजानीमो यथा येन प्रकारेण एतद्ब्रह्म अनुशिष्याद् उपदेशेच्छिष्यात्यभिप्रायः। यद्धि करणगोचरं तदन्यस्मै उपदेष्टुं शक्यं जातिगुणक्रियाविशेषणैः न तज्जात्यादिविशेषणवत् ब्रह्म तस्माद्विषयं शिष्य अनुपदेशेन प्रत्यायितुम् इति उपदेशे तदर्थग्रहणे च यत्न अतिशयकर्तव्यतां दर्शयति। न विद्मो न विजानीमो यतैतदनुशिष्यात् इति अत्यन्तम् एव उपदेशप्रकारप्रत्याख्याने प्राप्ते तद् अपवादः अयमुच्यते। सत्यमेवं प्रत्यक्षादिभिः प्रमाणैः न परः प्रत्याययितुं शक्यः। आगमेन तु शक्यत एव प्रत्यायितुम् इति तद् उपदेशार्थम् आगमम् आह। अन्यदेव तद्विदितात् अथो अविदितात् अधीति। अन्यदेव पृथगेव तत् यत् प्रकृतं श्रोत्रादीनां श्रोत्र्याद्युक्तम् अविषयश्च तेषाम्। तद्विदिताद् अन्यदेव हि विदितं नाम यद्विक्रियया अतिशयेन आप्तं विदितक्रियाकर्मभूतं क्वचित् किञ्चित् कस्यचिद् विदितं स्यात् इति। सर्वमेव व्याकृतं विदितमेव तस्माद् अन्यदेवेत्यर्थः। अविदितम् अज्ञातं तर्हि इति प्राप्त आह। अतः अपि विदितविपरीताद् अव्याकृत अविद्यालक्षणद्व्याकृतबीजात् अधि इति उपर्यर्थे लक्षणया अन्यद् इत्यर्थः। यद्धि यस्माद्धि उपरि भवति तत् तस्माद् अन्यत् इति प्रसिद्धम्। यद्विदितं तदल्पं मर्त्यं दुःखात्मकं च इति हेयम्। तस्मात् विदित अन्यद्ब्रह्म इत्युक्ते तु हेयत्वम् उक्तं स्यात्। तथा अविदिताद् अधि इत्युक्ते अनुपदेयत्वम् उक्तं स्यात्। कार्यार्थं हि कारणम् अन्यत् अन्येन उपदीयते। अतश्च न वेदितुः अन्यस्मै प्रयोजनाय उपादेयं भवति इति। एवं विदित अविदिताभ्याम् अन्यत् इति हेयोपादेयप्रतिषेधेन स्वात्मनः अनन्यत्वात् ब्रह्मविषयजिज्ञासा शिष्यस्य निवर्तिता स्यात्।
न ह्यन्यस्य स्वात्मनः विदित अविदिताभ्याम् अन्यत्वं वस्तुनः सम्भवतीति आत्मा ब्रह्मेत्येष वाक्यार्थः। अयमात्मा ब्रह्म य आत्मा पहता पाप्मा यत्साक्षादपरोक्षाद् ब्रह्म य आत्मा सर्वान्तरः इत्यादि श्रुत्यन्तरेभ्यश्चेति। एवं सर्वात्मनः सर्वविशेषरहितस्य चिन्मात्रज्योतिषः ब्रह्मत्वप्रतिपादकस्य वाक्यार्थस्य आचार्य उपदेशपरम्परया प्राप्तव्यम् आह इति शुश्रुम इत्यादि। ब्रह्म च एवम् आचार्य उपदेशपरम्परया एव अधिगन्तव्यं न तर्कतः प्रवचनमेधा बहुश्रुततपो यज्ञादिभिश्च इति एव शुश्रुम श्रुतवन्तः वयं पूर्वेषाम् आचार्याणां वचनं। ये आचार्या नः अस्मभ्यं ब्रह्म व्याचचक्षिरे व्याख्यातवन्तः विस्पृष्टं कथितवन्तः तेषाम् इत्यर्थः। अन्यदेव तद्विदितात् अथो अविदितात् अधि इत्यनेन वाक्येन आत्मा ब्रह्मेति प्रतिपादिते श्रोतुः आशंका जाता। कथं नु आत्मा ब्रह्म? आत्मा हि नामाधिकृतः कर्मणि उपासने च संसारी कर्मोपासनं वा साधनम् अनुष्ठाय ब्रह्मादिदेवान् स्वर्गं वा प्राप्तुमिच्छति। तस्मात् अन्य उपास्यः विष्णुः ईश्वरः इन्द्रः प्राणो वा ब्रह्म भवितुम् अर्हति, न तु आत्मा। लोकप्रत्यय विरोधात्। यथा अन्ये तार्किका ईश्वराद् अन्य आत्मा इत्याचक्षते, तथा कर्मिणः यजामुं यजेति अन्य एव देवता उपासते। तस्मात् युक्तं यद् विदितम् उपास्यं तद् ब्रह्म भवेत्, ततः अन्य उपासक इति। ताम् एताम् आशंकां शिष्यलिङ्गेन उपलक्ष्य तद्वाक्याद्वा आह मैवं शङ्किष्ठाः। यद्वाचानभ्युदितं येन वागभ्युद्यते तदेव ब्रह्मत्वं विद्धि नेदं यदिदमुपासते। यत् चैतन्यमात्रसत्ताकं वाचा वागिति जिह्वामूलादि अष्टसु स्थानेषु विषक्तम् आग्नेयं वर्णानाम् अभिव्यञ्जकं करणं वर्णाश्च अर्थसङ्केतपरिच्छिन्ना एतावन्न एवं क्रमप्रयुक्ता इति। एवं तद् अभिव्यङ्ग्यशब्दः पदं वागिति उच्यते। अकारो वै सर्वा वाक्सैषा स्पर्शान्तस्तोष्मभिर्व्यज्यमाना वह्नि नानारूप भवति इति श्रुतेः। मितम् अमितं स्वरः सत्य अनृते एष विकारः यस्य तस्य वाचा पदत्वेन परिच्छिन्नया करणगुणवत्या अनभ्युदितम् अप्रकाशितम् अनभ्युक्तम्। येन ब्रह्मणा विवक्षते अर्थे स करणा वाग् अभ्युद्यते चैतन्यज्योतिषा प्रकाश्यते प्रयुज्यते इत्येतद्यवाचोह वागित्युक्तं। वदन्वाक् यो वाचं मन्तरो यमयति इत्यादि च वाजसेनयके। या वाक् पुरुषेषु सा घोषेषु प्रतिष्ठिता कश्चित्तानां वेदब्राह्मणः इति प्रश्नमुत्पाद्य प्रतिवचनम् उक्तम्। स वाग्यया स्वप्ने भाषते इति। सा हि वक्तुः वक्तिर्नित्या वाक् चैतन्यज्योतिः स्वरूपा, न हि वक्तुर्वक्ते विपरिलोपो विद्यते इति श्रुतेः। तदेव आत्मस्वरूपं ब्रह्म निरतिशयं भूमाख्यं बृहत्वाद् ब्रह्मेति विद्धि विजानीहि त्वम्। यैः वागाद्युपाधिभिर्वाचः हवाक् चक्षुश्च चक्षुः श्रोत्रस्य श्रोत्रं मनसो मनः कर्ता भोक्ता विज्ञाता नियन्ता प्रशासिता विज्ञानम् आनन्दं ब्रह्म इत्येवम् आदयः संव्यवहारे असंव्यवहारे निर्विशेषे परे साम्ये ब्रह्मणि प्रवर्तन्ते। तान् व्युदस्य आत्मानमेव निर्विशेषं ब्रह्म विद्धि इति एव शब्दार्थः। नेदं ब्रह्म यदिदम् इत्युपाधिभेदविशिष्टम् आत्मन ईश्वरादि उपासते ध्यायन्ति।
तदेव ब्रह्मत्वं विद्धि इत्युक्तः अपि नेदं ब्रह्म इति अनात्मनः अब्रह्मत्वं पुनः उच्यते नियमार्थम् अन्यब्रह्मबुद्धिपरिसङ्ख्यानार्थं वा यन्मनसा न मनुते येनाहुर्मनोमतं तदेव ब्रह्मत्वं विद्धि नेदं यदिदमुपासते यन्मनसा न मनुते मन इत्यन्तःकरणबुद्धि मनसः एकत्वेन गृह्यते मनुते अनेनेति मनः सर्वकरणसाधारणं सर्वविषयव्यापकत्वात् कामसङ्कल्पो विचिकित्सा श्रद्धा धृतिरधृतिर्ह्रीर्धीर्भीरित्येतत् सर्वं मन एव इति श्रुतेः कामादिवृत्तिमन्मनः तेन मनसा यच्चैतन्यज्योतिर्मनसः अवभासकं न मनुते न संकल्पयति नापि निश्चिनोति लोकः मनस अवभासकत्वेन नियन्तृत्वात् सर्वविषयं प्रति प्रत्यग एवेति स्वात्मनि न प्रवर्तते अन्तःकरणम् अन्तस्तेन हि चैतन्यज्योतिषावभासितस्य मनसः मननसामर्थ्यं तेन सावृत्तिकं मनः येन ब्रह्मणा मतं विषयीकृतं व्याप्तम् आहुः कथयन्ति ब्रह्मविदः तस्मात् तदेव मनसा आत्मानं प्रत्यक्चेतयितारं ब्रह्म विद्धि नेदमित्यादि पूर्ववत् यच्चक्षुषा न पश्यति येन चक्षुषिः पश्यति तदेव ब्रह्मत्वं विद्धि नेदं यदिदमुपासते यच्चक्षुषा न पश्यति न विषयीकरोति अन्तःकरणवृत्तिसंयुक्तेन लोकः येन चक्षुंषि अन्तःकरणवृत्तिभेदभिन्नचक्षुषीर्वृत्तिः पश्यति चैतन्यात्मज्योतिषा विषयीकरोति व्याप्नोति तदेवेत्यादि पूर्ववत् यच्छ्रोत्रेण न शृणोति येन श्रोत्रमिदं श्रुतं तदेव ब्रह्मत्वं विद्धि नेदं यदिदमुपासते यच्छ्रोत्रेण न शृणोति दिग्देवतादि अधिष्ठान आकाशकार्येण मनोवृत्तिसंयुक्तेन विषयीकरोति लोकः येन श्रोत्रम् इदं श्रुतं यत् प्रसिद्धं चैतन्य आत्मज्योतिषा विषयीकृतं तदेव इत्यादि पूर्ववत् यत्प्राणेन न प्राणति येन प्राणः प्रणीयते तदेव ब्रह्मत्वं विद्धि नेदं यदिदमुपासते यत् प्राणेन घ्राणेन पार्थिवेन नासिकापुटान्तरवस्थितेन अन्तःकरण प्राणवृत्तिभ्यां सहितेन यन्न प्राणिति गन्धवन्न विषयीकरोति येन चैतन्यात्मज्योतिषावभास्यत्वेन स्वविषयं प्रति प्राणः प्रणीयते तदेवेत्यादि सर्वं समानम् एवं हेय उपादेय विपरीतस्त्वम् आत्मा ब्रह्मेति प्रत्याययितः शिष्यः अहमेव ब्रह्मेति सुष्ठुः वेदाहमिति मा गृह्णीयात् इति आशयात् आह आचार्यः शिष्यबुद्धिविचालनार्थं यदीत्यादि नन्विष्टैवसु वेदाहम् इति निश्चिता प्रतिपत्तिः सत्यम् इष्टा निश्चिता प्रतिपत्तिः न हि सु वेदाहमिति यद्धि वेद्यं वस्तु विषयी भवति तत् सुष्ठु वेदितं शक्यं दाह्यमिव दग्धुम् अग्नेः दग्धुर्न तु अग्नेः स्वरूपमेव सर्वस्य हि वेदितुः स्व आत्मा ब्रह्मेति सर्ववेदान्तानां सुनिश्चितोऽर्थः इह च तदैव प्रतिपादितं प्रश्नप्रतिवचन उक्त्या श्रोत्रस्य श्रोत्रम् इत्याद्या यद्वचनाभ्युदितम् इति च विशेषतः अवधीरितं ब्रह्मवित् सम्प्रदायनिश्चय उक्तः अन्यदेवा तद्विदिता दतो अविदिता दधी इति उपन्यस्तम् उपसंहरिष्यति च अविज्ञातं विजानतं विज्ञानम् अविजानताम् इति तस्माद् यद्युक्तमेव शिष्यस्य सुवेदेति बुद्धिं निराकर्तुं न हि वेदिता वेदितुर्वेदितुं शक्यः अग्निर्दग्धुरिव दग्धुमग्नेः न च अन्यः वेदिता ब्रह्मणः अस्ति यस्य वेद्यम् अन्यत् स्यात् ब्रह्म नान्यदतोऽस्ति विज्ञात्रे इति अन्यः विज्ञाता प्रतिषिध्यते तस्मात् सुष्ठुवेदाहं ब्रह्मेति प्रतिपत्तिर्मिथ्यैव तस्मात् युक्तमेवाह आचार्यो यदीत्यादि
यदि मन्यसे सुवेदेति दहरमेवापि नूनं त्वं वेथ ब्रह्मणो रूपं यदस्य त्वं यदस्य देवेष्वथतु मीमागुं स्वयमेव ते मन्यविदितम्। यदि कदाचित् मन्यसे सुवेदेति सुष्ठुवेदाहं ब्रह्मेति, कदाचित् यथा श्रुतं दुर्विज्ञेयमपि क्षीणदोषः सुमेधाः कश्चित् प्रतिपद्यते कश्चिन्न इति साशङ्कम् आह यदीत्यादि। दृष्टं च य एषोक्षिणिपुरुषो दृश्यत एष आत्मेति होवाचैतत् अमृतम् अभयम् एतद् ब्रह्म इत्युक्ते प्राजापत्यः पण्डितोऽप्यसुरराड् विरोचनः स्वभावदोषवशात् अनुपपद्यमानम् अपि विपरीतार्थं शरीरम् आत्मा इति प्रतिपन्नः। तथा इन्द्रः देवराट् सकृद्विस्तृरुक्तं च अप्रतिपद्यमानः स्वभावदोषक्षयम् अपेक्ष्य चतुर्थे पर्याये प्रथम उक्तमेव ब्रह्म प्रतिपन्नवान्। लोकेऽपि एकस्माद् गुरोः शृण्वतां कश्चित् यथावत् प्रतिपद्यते, कश्चित् यथावत्, कश्चित् विपरीतं, कश्चिन्न प्रतिपद्यते। किमु वक्तव्यम्? अतीन्द्रियम् आत्मतत्त्वम्। अत्र हि विप्रतिपन्नाः सद् असद्वादिनः तार्किकाः सर्वे। तस्माद् विदितं ब्रह्मेति सुनिश्चितोक्तम् अपि विषयप्रतिपत्तित्वाद् यदि मन्यसे इत्यादि साशङ्कं वचनं युक्तमेव आचार्यस्य। दहरम् अल्पमेवापि नूनं त्वं वेत्थि जानीषे ब्रह्मणो रूपम्। किम् अनेकानि ब्रह्मणः रूपाणि महन्त्यर्भकानि च येनाह दहरमेवेत्यादि। बाढम् अनेकानि हि नामरूप उपाधिकृतानि ब्रह्मणः रूपाणि न स्वतः। स्वतस्तु अशब्दम् अस्पर्शम् अरूपम् अव्ययम् तथा रसं नित्यम् अगन्धवच्च यत् इति शब्दादिभिः सह रूपाणि प्रतिषिध्यते। ननु येनैव धर्मेण यद्रूप्यते तदैव तस्य स्वरूपमिति ब्रह्मणः अपि येन विशेषेण निरूपणं तदेव तस्य स्वरूपं स्यात्। अत उच्यते चैतन्यं पृथिव्यादीनाम् अन्यतमस्य सर्वेषां विपरिणतानां वा धर्मो न भवति, तथा श्रोत्रादीनाम् अन्तःकरणस्य च धर्मः न भवति इति ब्रह्मणः रूपमिति ब्रह्मरूप्यते चैतन्येन। तथा च उक्तं विज्ञानमानन्दं ब्रह्म विज्ञानघन एव सत्यं ज्ञानम् अनन्तं ब्रह्म प्रज्ञानं ब्रह्म इति च ब्रह्मणो रूपं निर्दिष्टं श्रुतिषु। सत्यमेव, तथापि तदन्तःकरणदेहेन्द्रिय उपाधिद्वारेणैव विज्ञानादिशब्दैः निर्दिश्यते। तदनुकारित्वात् देहादिवृद्धिसङ्कोच उच्छेदादिषु नाशेषु च न स्वतः। अविज्ञातं विजानतां विज्ञातमविजानताम् इति स्थितं भविष्यति। यदस्य ब्रह्मणः रूपमिति पूर्वेण सम्बन्धः न केवलम् अध्यात्म उपाधिपरिचिन्नस्यास्य ब्रह्मणः रूपं त्वम् अल्पं वेत्थः। यद्यपि अधिदेवतोपाधिपरिच्छिन्नस्यास्य ब्राह्मणः रूपं देवेषु वेत्थत्वं तदपि नूनं दहरमेव वेत्थत्वम् इति मन्येऽहम्। यत् आध्यात्मं यद् देवेषु तदपि च उपाधिपरिच्छिन्नत्वात् दहरत्वान्न निवर्तते। यत्तु विध्वस्त सर्व उपाधिविशेषं शान्तम् अनन्तम् एकम् अद्वैतं भूमाख्यं नित्यं ब्रह्म न तत्सुवेद्यम् इत्यभिप्रायः। यत् एवम् अथ नु तस्मात् मन्ये अद्यापि मीमांस्यां विचार्यमेव ते तव ब्रह्म। एवम् आचार्ययुक्तः शिष्य एकान्ते उपविष्टः समाहितः सन् यथा उक्तम् आचार्येण आगमार्थतः विचार्य तर्कश्च निधार्य स्व अनुभवं कृत्वा आचार्यसकाशम् उपगम्य उवाच मन्ये अहम् एतदानीं विदितं ब्रह्मेति।
नाहं मन्ये सुवेदेति नो न वेदेति वेद च यो नस्तद्वेद तद्वेद नो न वेदेति वेद च न अहं मन्ये सुवेदेति नैवाहं मन्ये सुवेद ब्रह्मेति नैव तर्हि विदितं त्वया ब्रह्मेत्युक्ते आह नो न वेदेति वेद च वेद चेति च शब्दान् न वेद च ननु विप्रतिषिद्धं नाहं मन्ये सुवेदेति नो न वेदेति वेद च इति यदि न मन्यसे सुवेदेति कथं मन्यसे वेद च इति अथ मन्यसे वेदैवेति कथं च मन्यसे सुवेदेति एकं वस्तु येन ज्ञायते तेनैव तदेव वस्तु न सुविज्ञायत इति विप्रतिषिद्धं संशयं विपर्ययो वर्जयित्वा न च ब्रह्म संशयित्वेन ज्ञेयं विपरीतत्वेन वेति नियन्तुं शक्यम् संशय विपर्ययौ हि सर्वत्र अनर्थकरत्वेनैव प्रसिद्धौ एवम् आचार्येण विचाल्यमानः अपि शिष्यः न विचचाल अन्यदेव तद्विधितादथो अविधितादधि इति आचार्ययुक्तम् आगमसम्प्रदायबलात् उपयुक्त अनुभवबलाच्च जगर्ज च ब्रह्मविद्यायां दृढनिश्चयतां दर्शयन्नात्मनः कथम् इत्युच्यते यो नः कश्चिद्नः अस्माकं सब्रह्मचारिणां मध्ये तन्मदुक्तं वचनं तत्त्वतो वेद स तद्ब्रह्म वेद किं पुनः तद्वचनमित्यत आह नो न वेदेति वेद च इति यदेव अन्यदेव तद्विदितादथो अविदितादधि इत्युक्तं तदेव वस्तु अनुमानानुभावाभ्यां संयोज्य निश्चितं वाक्य अन्तरेण नो न वेदेति वेद च इत्यवोचत् आचार्य बुद्धि संवादार्थं मंदबुद्धिग्रहणव्यपोहार्थं च तथा च गर्जितम् उपपन्नं भवति यो नस्तद्वेद तद्वेद इति शिष्याचार्य संवादात् प्रतिनिवृत्त्यस्वेन रूपेण श्रुतिः समस्त संवाद निवृत्तम् अर्थमेव बोधयति तस्यां बोधयति यस्या मतमित्यादिना यस्या मतं तस्य मतं मतं यस्य न वेदसः अविज्ञातं विजानतां विज्ञानम् अविजानताम् यस्य ब्रह्मविदः अमतम् अविज्ञातम् अविदितं ब्रह्मेति मतम् अभिप्रायः निश्चयः तस्य मतं ज्ञातं सम्यक् ब्रह्मेत्यभिप्रायः यस्य पुनः मतं ज्ञातं विदितं मया ब्रह्मेति निश्चयः न वेदैव सः न ब्रह्म विजानाति सः विद्वद् अविदुषयोर्यथोक्तौ पक्षौ अवधारयति अविज्ञातं विजानताम् इति अविज्ञातम् अमतम् अविदितमेव ब्रह्म विजानतां सम्यक् विदितवताम् इत्येतत् विज्ञातं विदितं ब्रह्म अविजानताम् असम्यक्दर्शिनाम् इन्द्रियमनोबुद्धि एषु आत्मदर्शिनाम् इत्यर्थः न तु अत्यन्तमेव व्युत्पन्नबुद्धीनां न हि तेषां विज्ञातम् अस्माभिर्ब्रह्मेति मतिर्भवति इन्द्रियमनोबुद्धि उपादिषु आत्मदर्शिनां तु ब्रह्म उपाधि विवेक अनुपलम्भनात् बुद्धि उपादेशश्च विज्ञातत्वाद् विदितं ब्रह्मेत्युपपद्यते भ्रान्तिरित्यतः असम्यक् दर्शनं पूर्वपक्षत्वेन उपन्यस्यते विज्ञातम् अविजानतामिति अथवा हेत्वर्थ उत्तरार्धे अविज्ञातम् इत्यादिः अविज्ञातं विजानताम् इत्यवधृतं यदि ब्रह्म अत्यन्तम् एव अविज्ञातं लौकिकानां ब्रह्मविदां च अविशेषः प्राप्तः अविज्ञातं विजानतामिति च परस्परविरुद्धं कथं तु तद्ब्रह्म सम्यग् विदितं भवतीत्येवम् अर्थम् आह प्रतिबोधविदितं मतम् अमृतत्वं हि विन्दते आत्मना विन्दते वीर्यं विद्यया विन्दते अमृतम् प्रतिबोधविदितं बोधं प्रतिविदितं बोधशब्देन बौद्धाः प्रत्यया उच्यन्ते सर्वे प्रत्यया विषयी भवन्ति यस्य स आत्मा सर्वबोधान् प्रतिबुध्यते
सर्वप्रत्ययदर्शी चिच्छक्तिस्वरूपमात्रप्रत्ययैरेव प्रत्ययेषु अविशिष्टतया लक्ष्यते न अन्यद्वारमन्तरात्मनो विज्ञानाय। अतः प्रत्ययप्रत्यगात्मतया विदितं ब्रह्म यदा तदा तन्मतं तत्सम्यक् दर्शनम् इत्यर्थः। सर्वप्रत्ययदर्शित्वे च उपजननाय अपायवर्जितदृक्स्वरूपता नित्यत्वं विशुद्धस्वरूपत्वम् आत्मत्वं निर्विशेषैकत्वं च सर्वभूतेषु सिद्धं भवेत्। लक्षणभेदाभावाद् व्योम्न इव घटगिरिगुहादिषु विदित अविदिताभ्याम् अन्यद् ब्रह्म इति आगमवाक्यार्थ एवं परिशुद्ध एव उपसंहृतो भवति। दृष्टेर्द्रष्टा श्रुतेश्रोत्रा मतेर्मन्ता विज्ञातेर्विज्ञाता इति हि श्रुत्यन्तम्। यदा पुनः बोधक्रियाकर्तेति बोधक्रियालक्षणेन तत्कर्तारं विजानाति इति बोधलक्षणेन विदितं प्रतिबोधविदितमिति व्याख्याते। यथा यो वृक्षशाखाश्चालयति स वायुरिति तद्वत्। तदा बोधक्रियाशक्तिम् अनात्मा द्रव्यं न बोधस्वरूप एव। बोधस्तु जायते विनश्यति च। यदा बोधो जायते तदा बोधक्रियया स विशेषः। यदा बोधो नश्यति तदा नष्टबोधो द्रव्यमात्रं निर्विशेषः। तत्रैव सति विक्रियात्मकः सावयवः अनित्यः अशुद्धः इत्यादयो दोषा न परिहर्तुं शक्यन्ते। यदपि काणादानाम् आत्ममनसंयोगजबोध आत्मनि समवैति अत आत्मनि बोधृत्वं न तु विक्रियात्मक आत्मा। द्रव्यमात्रस्तु भवति घट इव रागसमवायि। अस्मिन् पक्षे अपि अचेतनं द्रव्यमात्रं ब्रह्मेति। विज्ञानमानन्दं ब्रह्म प्रज्ञानं ब्रह्म इत्याद्या श्रुतयो बाधिताः स्युः। आत्मनः निरवयवत्वेन प्रदेशाभावात् नित्यसंयुक्तत्वाच्च मनसः स्मृतिः उत्पत्ति नियम अनुपपत्तिः अपरिहार्या स्यात्। संसर्गधर्मित्वं च आत्मनः श्रुतिस्मृति न्यायाद् विरुद्धं कल्पितं स्यात्। असंगो न हि सज्जते असक्तं सर्वभृत् इति हि श्रुतिस्मृति। न्यायाश्च गुणवद्गुणवता संसृज्यते न अतुल्या जातीयम्। अतः निर्गुणं निर्विशेषं सर्वविलक्षणं केनचित् अपि अतुल्यजातीयेन संसृज्यते इत्येतद् न्यायविरुद्धं भवेत्। तस्मात् नित्यालुप्तज्ञानस्वरूपज्योतिरात्मा ब्रह्मेत्ययमर्थः। सर्वबोधबोधृत्वे आत्मनः सिद्ध्यति न अन्यथा। तस्मात् प्रतिबोधविदितं मतम् इति यथा व्याख्याता एव अर्थः अस्माभिः। यत् पुनः स्वसंवेद्यता प्रतिबोधविदितम् इत्यस्य वाक्यस्य अर्थः वर्ण्यते तत्र भवति स उपाधिकत्वेन बुद्धि उपाधिस्वरूपत्वेन भेदं परिकल्प्यात्मानात्मानं वेति इति संव्यवहारः। आत्मन्येवात्मनं पश्यति स्वयमेवात्मानात्मनं वेत्थत्वं पुरुषोत्तम इति। न तु निरुपाधिकस्य आत्मन एकत्वे स्वसंवेद्यता परसंवेद्यता वा संभवति। संवेदनस्वरूपत्वात् वेदनान्तर अपेक्षा च संभवति। यथा प्रकाशस्य प्रकाशान्तर अपेक्षया न संभवः तद्वत्। बौद्धपक्षे स्वसंवेद्यतायां तु क्षणभङ्गुरत्वं निरात्मकत्वं च विज्ञास्य स्यात्। न हि विज्ञातुर्विज्ञातेर्विपरिलोपो विद्यते अविनाशित्वात्। नित्यं विभुं सर्वगतं सा वा एष महानजा आत्मा जरो अमरो अमृतो भयः इत्याद्याः श्रुतयो बाध्येरन्। यत्पुनः प्रतिबोधशब्देन निनिर्मितो बोधः प्रतिबोधः यथा सुप्तस्य इत्यर्थं परिकल्पयन्ति सकृद्विज्ञानं प्रतिबोध इत्यपरे। निनिर्मितः सन्निमित्तः सकृद्वा असकृद्वा प्रतिबोध एव हि सः।
अमृतत्वम् अमरणभावं स्वात्मन्यवस्थानं मोक्षं हि यस्माद् विन्दते लभते यथा उक्तं प्रतिबोधात् प्रतिबोधविदितात्मकात् तस्मात् प्रतिबोधविदितमेव मतिर् इत्यभिप्रायः। बोधस्य हि प्रत्यगात्मविषयत्वं च मतम् अमृतत्वे हेतुः। न हि आत्मनः अनात्मत्वम् अमृतत्वं भवति। आत्मत्वाद् अनात्मनः अमृतत्वं निनिर्मितमेव। एवं मर्त्यमान आत्मनः यद् अविद्यया अनात्मत्वप्रतिपत्तिः। कथं पुनर्यथोक्त आत्मविद्यया अमृतत्वं विन्दत इत्यत आह। आत्मना स्वेन रूपेण विन्दते लभते वीर्यं बलं सामर्थ्यं। धनसहाय मंत्र औषधि तपो योगकृतं वीर्यं मृत्युं न शक्नोत्यभिभवितुम् आनित्यवस्तुकृतत्वात्। आत्मविद्याकृतं तु वीर्यम् आत्मैव विन्दते न अन्येन इत्यतः अनन्यसाधनत्वात् आत्मविद्यावीर्यस्य तदेव वीर्यं मृत्युं शक्नोत्यभिभवितुम्। यत एवं आत्मविद्याकृतं वीर्यम् आत्मैव विन्दते। अतः विद्यया आत्मविषयस्य विन्दते अमृतम् अमृतत्वम्। नायमात्मा बलहीनेन लभ्यः इति अथर्वणे। अतः समर्थो हेतुः अमृतत्वं हि विन्दत इति। कष्टा खलु सुर नर तिर्यक् प्रेतादिषु संसारदुःखबहुलेषु प्राणिनि कायेषु जन्म जरा मरण रोगादि संप्राप्तिरज्ञानात्। अतः इह चेदवेदी अथ सत्यमस्ति नो चेदिहावेदीन्महती विनष्टिः। भूतेषु भूतेषु विचित्य धीराः प्रत्यास्मान् लोकादमृता भवन्ति। इह एव चेत् मनुष्यः अधिकृतः समर्थः सन् यदि अवेदीद् आत्मानं यथा उक्तलक्षणं विदितवान् यथा उक्तेन प्रकारेण अथ तदा अस्ति सत्यं मनुष्यजन्मनि अविनाशः अर्थवत्ता वा सद्भावो वा परमार्थता वा सत्यं विद्यते। न चेदिहावेदीदिति। न चेत् इह जीवंश्चेत् अधिकृतः अवेदीत् न विदितवान् तदा महती दीर्घा अनन्ता विनष्टिः। विनाशनं जन्म जरा मरणादि प्रबंध विच्छेद लक्षणा संसार गतिः। तस्मादेवं गुणदोषौ विजानन्तः ब्राह्मणः भूतेषु भूतेषु सर्वभूतेषु स्थावरेषु चरेषु च एकम् आत्मतत्त्वं ब्रह्मं विचित्य विज्ञाय साक्षात्कृत्य धीराः धीमन्तः प्रेत्य व्यापृत्य माम् अहं भावलक्षणात् अविद्यारूपात् अस्माद् लोकात् उपरम्य सर्व आत्मैकत्वभावम् अद्वैतम् आपन्नाः सन्तः अमृता भवन्ति ब्रह्मैव भवन्ति इत्यर्थः। स यो ह वै तत्परमं ब्रह्म वेद ब्रह्मैव भवति इति श्रुतेः। अविज्ञातं विजानताम् विज्ञातम् अविजानताम् इत्यादि श्रवणात् यद् अस्ति तद्विज्ञातं प्रमाणैः यन्नास्ति तदविज्ञातं शशविषाणकल्पम् अत्यन्तमेव सद् दृष्टम्। तथेदं ब्रह्मविज्ञातत्वात् असत् एवेति मन्दबुद्धीनां व्यामोहो मा भूत् इति तदर्थे अयम् आख्यायिका आरभ्यते। तदेव हि ब्रह्म सर्वप्रकारेण प्रशास्तृ देवानामपि परो देवः ईश्वराणामपि परमेश्वरः दुर्विज्ञेयो देवानां जयहेतुः असुराणां पराजयहेतुः। तत्कथं नास्ति इति एतस्य अर्थस्य अनुकूलानि हि उत्तराणि वचांसि दृश्यन्ते। अथवा ब्रह्मविद्यायाः स्तुतये। कथं? ब्रह्मविज्ञानाद्दि अग्न्यादयो देवा देवानां श्रेष्ठत्वं जग्मुः ततोऽप्यतितराम् इन्द्र इति। अथवा दुर्विज्ञेयं ब्रह्मेत्येतत् प्रदर्श्यते येन अज्ञादयः अतितेजसः अपि क्लेशेनैव ब्रह्म विदितवन्तः तथा इन्द्रो देवानाम् ईश्वरः अपि सन्निति। वक्ष्यमाणम् उपनिषद्विधिपरं वा सर्वं ब्रह्मविद्या व्यतिरेकेण प्राणिनां कर्तृभोक्तृत्वाद्यभिमानः मिथ्या
इत्येतद्दर्शनार्थं वा आख्यायिका यथा देवानां जयाद्यभिमानः तद्वत् इति। ब्रह्माह देवेभ्यो विजिज्ञे तस्य ह ब्रह्मणो विजये देवा अमहीयन्त। ब्रह्मा यथा उक्तलक्षणं परं ह किल देवेभ्यः अर्थाय विजिज्ञे जयं लब्धवत् देवासुराणां च संग्रामे असुरान् जित्वा जगदरातीन् ईश्वरसेतुभेतॄन् देवेभ्यः जयं तत्फलं च प्रायच्छज्जगतः स्थेम्ने। तस्यः किल ब्रह्मणः विजये देवाः अज्ञादयः अमहीयन्त महिमानं प्राप्तवन्तः। त ऐक्षान्तमस्माकमेवायं विजयोऽस्माकमेवायं महिमेति तद्धैषां विजिज्ञौ तेभ्यो ह प्रादुर्बभूव तन्न व्यजानत किमिदं यक्षमिति। तदा आत्मसंस्थस्य प्रत्यगात्मन ईश्वरस्य सर्वज्ञस्य सर्वक्रियाफलसंयोजयितुः प्राणिनां सर्वशक्तेः जगतः स्थितिं चिकीर्षोः अयं जयो महिमा चेत्यजानन्तः ते देवा ऐक्षन्त ईक्षितवन्तः। अज्ञादिस्वरूपपरिच्छिन्न आत्मकृतः अस्माकमेव अयं विजयः अस्माकमेवायं महिमा अग्निवायु इन्द्रित्वादिलक्षणः जयफलभूतः अस्माभिः अनुभूयते न अस्मात् प्रत्यगात्मभूतेश्वरकृत इति। एवं मिथ्या अभिमानेक्षणवता तद् ह किल येषामित्येक्षणं विजिज्ञौ विज्ञातवत् ब्रह्म सर्वेक्षितृ हि तत् सर्वभूतकरणप्रयोक्तृत्वात् देवानां च मिथ्याज्ञानमुपलभ्यम् एव असुरवत् मिथ्या अभिमानात् पराभवेयुः इति तदनुकम्पया देवान् मिथ्या अभिमान अपनोदनेन अनुगृह्णीयाम् इति तेभ्यः देवेभ्यः ह किलार्थाय प्रादुर्बभूव स्वयोगमाहात्म्यां निर्मितेन अत्यद्भुतेन विस्मापनीयेन रूपेण देवानाम् इन्द्रियगोचरे प्रादुर्बभूव प्रादुर्भूतवत्। तत्प्रादुर्भूतं ब्रह्म न व्यजानत नैव विज्ञातवन्तः देवाः किमिदं यक्षं पूज्यं महद्भूतमिति। ते अग्निब्रुवन् जातवेद एतद्विजानीहि किमिदं यक्षमिति तथेति। ते तदजानन्तः देवाः स अन्तर्भयास्तद्विजिज्ञासवः अग्निम् अग्रगामिनं जातवेदसं सर्वज्ञकल्पम् अब्रुवन् उक्तवन्तः। हे जातवेद एतद् अस्मात् गोचरस्थं यक्षं विजानीहि विशेषतः बुध्यस्व त्वं नस्तेजस्वी किमेतद्यक्षमिति। तदभ्यद्रवत्तमभ्यदवत् को वासीत् अग्निर्वा अहमस्मीत्यब्रवीज्जातवेदा वा अहमस्मीति। तथा अस्तु इति तद्यक्षम् अभिअद्रवत् तत्प्रति गतवान् अग्निः तं च गतवन्तं पिप्रच्युषुं तत्समीपे अप्रगल्भवत् तूष्णीं तद्यक्षम् अभ्यवदद् अग्निं प्रति अभाषत कोऽसौ इति। एवं ब्रह्मणः पृष्टः अग्निः अब्रवीत् अग्निर्वा अग्निनामाहं प्रसिद्धः जातवेदा इति च नामद्वयेन प्रसिद्धतया आत्मानं श्लाघयन्ति इति। तस्मिन्स्त्वयि किं वीर्यमित्यपीदं सर्वं देहेयं यदिदं पृथिव्यामिति। एवं मुक्तवन्तं ब्रह्मावोचत् तस्मिन् एवं प्रसिद्धगुणानामवति त्वयि किं वीर्यं सामर्थ्यम् इति। सः अब्रवीत् इदं जगत् सर्वं दहेयं भस्मीकुर्यां यद् इदं स्थावरादिपृथिव्याम् इति। पृथिव्यामित्युपलक्षणार्थं यतः अन्तरिक्षस्थमपि दह्यत एवाग्निना तस्मै तृणं निधावते तद्दहेति तदुपप्रेयाय सर्वजनेन तन्नः शशाकदग्धुं सतत एव निववृते नैतदशकं विज्ञातुं यदेतद्यक्षमिति। तस्मै एवम् अभिमानवते ब्रह्म तृणं निदध्यौ पुनराग्नेः स्थापितवत् ब्रह्मणा। एतत् तृणमात्रं ममाग्रतः दहः
न चेदसि दग्धुं समर्थः मुञ्च दग्धित्वाभिमानं सर्वत्र इत्युक्तः तत्तृणम् उपप्रेयाय तृणसमीपं गतवान् सर्वजवेन सर्व उत्साहकृतेन वेगेन गत्वा तत् न शशाक नाशकाद् दग्धुम् स जातवेदाः तृणं दग्धुम् अशक्तः व्रीडितः हतप्रतिज्ञस्तत एव यक्षादेव तूष्णीं देवान् प्रतिनिववृते निवृत्तः प्रतिगतवान् न एतद्यक्षम् अशकं शक्तवान् अहं विज्ञातुं विशेषतः यत् एतद्यक्षमिति। अथ वायुमब्रवीन् वायुवेतद्विजानीहि किमेतद्यक्षमिति तथेति तदभ्यद्रवत्तमभ्यदवत् को वासीति वायुर्वा अहमस्मीत्यब्रवीन् मातरिश्वा वा अहमस्मीति तस्मिन् स्त्वयि किं वीर्यमित्यपीद सर्वमाददीय यदिदं पृथिव्यामिति तस्मै तृणं निदधात् त्वेददादात् स्वेति तदुपप्रेयाय सर्वजवेन तन्न शशाकादातुं स तत एव निववृते नैतदशकुं विज्ञातुं यतेतत्यक्षमिति। अथ अनन्तरं वायुम् अब्रुवन् हे वायो एतद्विजानीहि इत्यादि समानार्थं पूर्वेण वानात् गमनात् गन्धानाद्वा वायुः मातरी अन्तरिक्षे श्वयतीति मातरिश्वा इदं सर्वमपि आददीय गृह्णीयां यदिदं पृथिव्याम् इत्यादि समानमेव। अथेन्द्रम् अब्रुवन् मघवन्नेतद्विजानीहि किमेतद्यक्षमिति तथेति तदभ्यद्रवत्तस्मात्तिरोदधे तद्विज्ञानाय अग्निम् अब्रुवन् तृणनिधाने अयम् अभिप्रायः अत्यन्तः सम्भावितयः अग्निमारुतयोः तृणदहनात् अशक्तस्य आत्मसम्भवनया शातिता भवेदिति। अथ इन्द्रम् अब्रुवन् मघवन्नेतद्विजानीहि इत्यादि पूर्ववत् इन्द्रः परमेश्वरः मघवा बलवत्वात् तथेति तदभ्यद्रवत् तस्मात् इन्द्रात् आत्मसमीपं गतात् तद्ब्रह्म तिरोदधे तिरोभूतम्। इन्द्रस्य इन्द्रत्वम् अभिमानः अतितरां निराकर्तव्य इत्यतः संवादमात्रमपि नादात् ब्रह्मेन्द्राय न तस्मिन्नेवकाशे स्त्रियामजगाम ब्रह्मशोभमानामुमा हैमवती तां होवाच किमेतद्यक्षमिति तद्यक्षं यस्मिन् आकाशे आकाशप्रदेशे आत्मानं दर्शयित्वा तिरोभूतम् इन्द्रश्च ब्रह्मणस्तिरोधानकाले यस्मिन् आकाशे आसीत् स इन्द्रः तस्मिन्नेव आकाशे तस्थौ किं तद्यक्षमिति ध्यानं न निववृते अग्न्यादिवत्। तस्य इन्द्रस्य यक्षे भक्तिं बुद्ध्वा विद्या उमारूपिणी प्रादुर्भूत् स्त्रीरूपा स इन्द्रस्ताम् उमां बहुशोभमानां सर्वेषां हि शोभमानानां शोभनतमा विद्या तदा बहुशोभमानेति विशेषम् उपपन्नं भविता हैमवती हेमकृताभरणवतीम् इव बहुशोभमानम् इत्यर्थः। अथवा उमैव हिमवतो दुहिता हैमवती नित्यमेव सर्वज्ञ ईश्वरेण सह वर्तत इति ज्ञातुं समर्थः इति कृत्वा ताम् उपजगाम इन्द्रस्तां उमां किल उवाच पप्रच्छ ब्रूहि किमेतद्दर्शयित्वा तिरोभूतं यक्षमिति। सा ब्रह्मेति होवाच ब्रह्मणो वा एतद्विजये महीयध्वमिति ततो हैव विदाञ्चकार ब्रह्मेति। सा ब्रह्मेति होवाच ह किल ब्रह्मणः वै ईश्वरस्यैव विजये ईश्वरेणैव जिता असुराः यूयं तत्र निमित्तमात्रम् तस्यैव विजये यूयं महीयध्वं महिमानं प्राप्नुथ एतदिति क्रियाविशेषणार्थम्। मिथ्या अभिमानस्तु युष्माकम् अस्माकम् एवायं विजयः अस्माकम् एवायं महीमते ततः तस्माद् उमावाक्यात् ह एव विदाञ्चकार ब्रह्मेति इन्द्रः अवधारणात् ततो हैव इति
न स्वातन्त्र्येण। यस्माद् अग्निवायुन्द्रा एते देवा ब्रह्मणः संवाददर्शनादिना समीप्युपगताः। तस्माद्वा एते देवो अतितरामिवान्या देवान्यदग्निर्वायुरिन्द्रास्ते ह्येनन्नेदेष्टितं पस्पृशुस्ते ह्येनत्प्रथमो विदाञ्चकार ब्रह्मेति। तस्मात् स्वैर्गुणैः अतितरामिव शक्तिगुणादिमहाभाग्यैः अन्यान् देवान् अतितराम् अतिशेरत इव एते देवाः। इव शब्द अनर्थकः अवधारणार्थो वा। यदग्निः वायुः इन्द्रास्ते हि देवा यस्मादेनद्ब्रह्म नेदेष्टितम् अन्तिकतमं प्रियतमं पस्पर्शुः स्पृष्टवन्तः यथा उक्तब्रह्मणैः संवादादिप्रकारैः ते हि यस्माच्च हेतो येनद्ब्रह्म प्रथमः प्रथमाः प्रधानाः सन्त इत्येतत्। विदाञ्चकार विदाञ्चक्रुः इत्येतद् ब्रह्मेति। यस्माद् अग्नि वायु अपि इन्द्रवाक्यादेव विदाञ्चक्रुतुः इन्द्रेण हि उमावाक्यात् प्रथमं श्रुतं ब्रह्मेति। तस्माद्वा इन्द्रो अतितरामिवान्यान् देवान् स ह्येनन्नेदेष्टितं पस्पर्श स ह्येनत्प्रथमो विदाञ्चकार ब्रह्मेति। तस्माद्वै इन्द्रः अतितरामिव अतिशेरत इव अन्यान् देवान् स ह्येनन्नेदिष्टितं पस्पर्श यस्मात् स ह्येनत्प्रथमः विदाञ्चकार ब्रह्मेत्युक्तर्थं वाक्यम्। तस्यैषादेशो यदेतद्विद्युतो विद्युतदा इति न्यमीमीषदा इत्यधिदैवतम्। तस्य प्रकृतस्य ब्रह्मणः एष आदेश उपमोपदेशः। निरुपमस्य ब्रह्मणः येन उपमानेन उपदेशः सो अयम् आदेशः इत्युच्यते। किं तत्? यदेतत् प्रसिद्धं लोके विद्युतः विद्युतद् विद्योतं कृतवदित्येतत् अनुपपन्नम् इति विद्युतः विद्योतम् इति कल्प्यते। इत्युपमार्थः। विद्युतो विद्युतनम् इव इत्यर्थः। यथा सकृद् विद्युतम् इति श्रुत्यन्तरे च दर्शनाद् विद्युदिव हि सकृद् आत्मानं दर्शयित्वा तिरोभूतं ब्रह्मदेवेभ्यः। अथवा विद्युतः तैजः इत्यध्याहार्यम्। विद्युतद् विद्योतितवत् इव। विद्युतस्तेजः सकृदविद्योतितवदित्येत्यभिप्रायः। इति शब्द आदेशप्रतिनिर्देशार्थः इत्ययमादेशः इति। ई शब्दः समुच्चयार्थः। अयं चापरस्तस्यादेशः। कोऽसौ? न्यमीमिषद्। यथा चक्षुः न्यमीमिषद् निमेषं कृतवत्। स्वार्थे णिच् उपमार्थम् एव आकारः। चक्षुषः विषयं प्रति प्रकाशतिरोभाव एव च इत्यर्थः। इति अधिदैवतं देवताविषयं ब्रह्मण उपमानदर्शनम्। अथाध्यात्मं यदेतद्गच्छतीव च मनोनेन चैतद् उपस्मरत्यभीक्ष्णः सङ्कल्पः। अथ अनन्तरम् अध्यात्मप्रत्यगात्मविषय आदेश उच्यते। यदेतद्गच्छतीव च मनः एतद्ब्रह्म ढौकत इव विषयीकरोति इव। यच्च अनेन मनसा एतद्ब्रह्म उपस्मरति समीपतः स्मरति साधकः। अभीक्ष्णं भृशम्। संकल्पश्च मनसः ब्रह्मविषयः। मन उपाधिकत्वाधिमनसः संकल्पस्मृत्यादिप्रत्ययैः अभिव्यज्यत ब्रह्म विषयीक्रियमाणम् इव। अतः स एष ब्रह्मणः अध्यात्म आदेशः। विद्युन्निमेषवत् अधिदैवतं द्रुतप्रकाशनधर्मि अध्यात्मं च मनः प्रत्ययसमाकाल अभिव्यक्तिधर्म इत्येष आदेशः। एवं आदिश्यमानं हि ब्रह्म मन्दबुद्धिगम्यं भवति इति ब्रह्मणः आदेश उपदेशः।
न हि निरुपाधिकमेव ब्रह्म मन्दबुद्धिभिः आकलयितुं शक्यं किञ्च तद्धतद्वनं नाम तद्वनमित्युपासितव्यं स य एतदेवं वेदाभिहैनः सर्वाणि भूतानि संवाञ्छति तद्ब्रह्म ह किल तद्वनं नाम तस्य वनं तद्वनं तस्य प्राणिजातस्य प्रत्यगात्मभूताद्वनं वननीयं संभजनीयम् अतः तद्वनं नाम प्रख्यातं ब्रह्म तद्वनम् इति यतः तस्मात् तद्वनमिति अनेनैव गुणाभिधानेन उपासितव्यं चिन्तनीयम् अनेन नाम्नोपासनस्य फलमाह स यः कश्चित् एतत् यथा उक्तं ब्रह्म एवं यथोक्तगुणं वेद उपास्ते अभिहयेनम् उपासकं सर्वाणि भूतानि अभिसंवाञ्छति ह प्रार्थयन्त एव यथा ब्रह्म एवम् अनुशिष्टः शिष्य आचार्यमुवाच उपनिषदम्भो ब्रूहीत्युक्तात उपनिषद् ब्राह्मिवावत उपनिषदमब्रूमेति उपनिषद् रहस्यं यच्चिन्त्यं भो भवान् ब्रूहि इति एवमुक्तवती शिष्ये आह आचार्यः उक्ता अभिहिता ते तव उपनिषत् का पुनः स इत्याह ब्राह्मीं ब्रह्मणः परमात्मना इयं ब्राह्मी तां परमात्मविषयत्वात् अतीतविज्ञानस्य वाव एव उपनिषदमब्रूमेति उक्तमेव परमात्मविषयम् उपनिषदम् अब्रूमेति अवधारयत्यनुत्तार्थम् परमात्मविषयम् उपनिषदं श्रुतवत उपनिषदं भो ब्रूहीति पृच्छतः शिष्यस्य कोऽभिप्रायः यदि तावत् श्रुतस्य अर्थस्य प्रश्नः कृतः ततः पृष्ठपेषणवत् पुनः उक्त अनर्थकः प्रश्नः स्यात् अथ सावकाश उक्त उपनिषत् स्यात् ततस्तस्याः फलवचन उपसंहारः न युक्तः प्रेत्यास्मान् लोकादमृता भवन्ति इति तस्माद् उक्त उपनिषच्छेषविषयः अपि प्रश्न अनुपपन्न एव अनविशेषितत्वात् कः तर्हि अभिप्रायः प्रष्टुरित्युच्यते किं पूर्वोक्त उपनिषत् शेषतया तत्सहकारी साधनान्तरपेक्षा निरपेक्षैव सापेक्षा चेत् अपेक्षितविषयम् उपनिषदं ब्रूहि अथ निरपेक्षा चेत् अवधारय पिप्पलादवन्नातः परमस्तीत्येवम् अभिप्रायः एतदुपपन्नम् आचार्यस्य अवधारणवचनम् उक्ता न उपनिषत् इति ननु न अवधारणमिदम् यथा अन्यद्वक्तव्यम् आह तस्यै तपोदमः इत्यादि सत्यं वक्तव्यम् उच्यते आचार्येण न तु उक्त उपनिषद् शेषतया तत्सहकारी साधनान्तर अभिप्रायेण वा किन्तु ब्रह्मविद्या प्राप्त्युपायाभिप्रायेण वेदैः तदङ्गैश्च सहपाठेन समीकरणात् तपः प्रभृतीनाम् न हि वेदानां शिक्षाद्यङ्गानां च साक्षात् ब्रह्मविद्याशेषत्वं सहकारिसाधनत्वं वा सम्भवति सहपाठितानामपि यथा योगं विभज्य विनियोगः स्यादिति चेत् यथा सूक्तवाकानुमन्त्रणमन्त्राणां यथा दैवतं विभागः तथा तपोदमकर्मसत्यादीनामपि ब्रह्मविद्याशेषत्वं तत्सहकारिसाधनत्वं वेति कल्प्यते वेदानां तदङ्गानां च अर्थप्रकाशत्वेन कर्म आत्मज्ञान उपायत्वम् इत्येवं ह्येयं विभागः युज्यते अर्थसम्बन्ध उपपत्तिसामर्थ्यात् इति चेत् न युक्तः न ह्ययं विभागः घटानां प्राञ्छति न हि सर्वक्रियाकारकफलभेदबुद्धितिरस्करण्या ब्रह्मविद्याया शेषपेक्षसहकारिसाधनसम्बन्धः वा युज्यते सर्वविषयव्यावृत्तप्रत्यगात्मविषयनिष्ठत्वाच्च ब्रह्मविद्यायाः तत्फलस्य च निःश्रेयसमस्य मोक्षामिच्छान् सदा कर्म त्यजेदेव साधनं
त्यजेतैव हि तज्ज्ञेयं युक्तः प्रत्यक्परं पदम्। तस्मात् कर्मणां सहकारित्वं कर्मशेष अपेक्षा वा न ज्ञानस्य उपपद्यते। ततः असदेव सूक्तवाकानुमन्त्रणवद्यथा योगं विभाग इति। तस्मात् अवधारणार्थतैव प्रश्नप्रतिवचनस्य उपपद्यते। एतावत्येवेयम् उपनिषदुक्तान्यनिरपेक्षा अमृतत्वाय तस्यैतपोदमः कर्मेति प्रतिष्ठा वेदा सर्वाङ्गानि सत्यमायतनम्। यामिमां ब्राह्मीम् उपनिषदां तव अग्रे अब्रूमेति तस्यैव तस्या युक्ताया उपनिषदः प्राप्त्युपायभूतानि तप आदीनि। तपः कायेन्द्रियमनसां समाधानं, दमः उपशमः, कर्म अग्निहोत्रादि। एतैर्हि संस्कृतस्य सद्वशुद्धिद्वारा तत्त्वज्ञानोत्पत्तिर्दृष्टा। दृष्टा हि अमृतादिकल्मषस्य उक्ते अपि ब्रह्मणि अप्रतिपत्तिर्विप्रतिपत्तिश्च यथा इन्द्रविरोचनप्रभृतीनाम्। तस्मात् वातितेषु वा बहुषु जन्मान्तरेषु तपादिभिः कृतः सत्त्वशुद्धेर्ज्ञानं समुत्पद्यते यथा श्रुतम्। यस्य देवे परा भक्तिर्यथा देवे तथा गुरौ तस्येते कथिता ह्यर्था प्रकाशन्ते महात्मनः इति मन्त्रवर्णात्। ज्ञानमुत्पद्यते पुंसां क्षयात् पापस्य कर्मणः इति स्मृतेश्च। इति शब्दः उपलक्षणवत् प्रदर्शनार्थः। इति एवम् आदि अन्यदपि ज्ञानोत्पत्तेरुपकारकम् अमानित्वम् अदम्भित्वम् इत्यादि उपदर्शितं भवति। प्रतिष्ठा पादौ पादविवास्याः तेषु हि सत्सु प्रतितिष्ठति ब्रह्मविद्या प्रवर्तते पद्भ्यामिव पुरुषः। वेदाश्चत्वारः सर्वाणि च अङ्गानि शिक्षादीनि षट् कर्मज्ञानप्रकाशत्वात् वेदानां तद्रक्षणार्थत्वात् अङ्गानां प्रतिष्ठात्वम्। अथवा प्रतिष्ठाशब्दस्य पादरूपकल्पनार्थत्वात् वेदास्तु इतराणि सर्वाङ्गानि शिर आदीनि। अस्मिन् पक्षे शिक्षादीनां वेदग्रहणेनैव ग्रहणं कृतं प्रत्येतव्यम्। अङ्गानि हि गृहीते अङ्गानि गृहीतानि एव भवन्ति तदायत्तत्वात् अङ्गानाम्। सत्यम् आयतनं यत्र तिष्ठति उपनिषत् तदायतनम्। सत्यमिति अमायिता अकौटिल्यं वाङ्मनः कायानां तेषु ह्याश्रयति विद्या ये अमायाविनः साधवः न असुरप्रकृतिषु मायाविषु न ह्येषु जिह्मामनृतं च माया च इति श्रुतेः। तस्मात् सत्यम् आयतनम् इति कल्प्यते। तप आदिषु एव प्रतिष्ठात्वेन प्राप्तस्य सत्यस्य पुनः आयतनत्वेन ग्रहणं साधन अतिशयत्वाज्ञापनार्थम्। अश्वमेधसहस्रं च सत्यं च तुलया धृतम्। अश्वमेधसहस्राच्च सत्यमेकं विशिष्यते इति स्मृतेः। यो वा एतामेवं वेदापहत्य पाप्मानमनन्ते स्वर्गे लोके ज्येये प्रतितिष्ठति। यो वै एतां ब्रह्मविद्यां केनेशितम् इत्यादिना यथा उक्तम् एवं महाभागं ब्रह्मः देवेभ्यः इत्यादिना स्तुतां सर्वविद्या प्रतिष्ठितां वेद अमृतत्वं हि विन्दते इत्युक्तमपि ब्रह्मविद्या फलम् अन्ते निगमयति। अपहत्य पाप्मानम् अविद्या कामकर्मलक्षणं संसारबीजं विधूय अनन्ते अपर्यन्ते स्वर्गे लोके सुखात्मके ब्रह्मणीत्येतत्। अनन्ते इति विशेषणान्न त्रिविष्टेऽपि अनन्तशब्द औपचारिकः अपि स्यात् इत्यतः ज्येये इति। ज्येये ज्यायसि सर्वमहत्तरे स्वात्मनि मुख्ये एव प्रतितिष्ठति न पुनः संसारम् आपद्यत इत्यभिप्रायः। परे ब्रह्मणि ज्येये महति सर्वमहत्तरे प्रतितिष्ठति। सर्ववेदान्तवेद्यं ब्रह्मा
आत्मत्वेन अवगम्य तदेव ब्रह्म प्रतिपद्यत इत्यर्थः। इति केनोपनिषत् पदभाष्यं सम्पूर्णम्। ॐ शान्तिः शान्तिः शान्तिः।